हरिः ॐ अस्मे रुद्रामे हना पर्वतासो वृत्रहत्ये भरहूतौ सजोखाः जहा शक्तो सते स्तुवते धायि वज्र इन्द्र ज्येष्ठा समाव अवन्तु देवाः शन्नो देवीरविष्टय आपो भवन्तु पीतये शञ्जोरविस्रवन्तु नः अतुलितबलधामम् हेमशैलावदेहम् दनुजमलकृशाणुम् ज्ञानिनामग्रगण्यम् सकलगुणनिधानम् वानराणामधीशम् रघुपतिप्रियभक्तम् वातजातन्नमामि गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजा परिपूर्णा।